ओम मानुभेदं घृतपावानः पिबतवसंवसपावानः पिबतान्तरिक्षस्य हवीरशिश्वाः दिशः प्रदिश आदिश उद्दिशो दिव्यः स्वाहा नवनीत समुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यतां भगवती दुर्गा देव्यै नमः स्नानीयं घृतं समर्पयामि घृतान्ते स्फोटकं ओं मा जो वः शिवतमो रसस्तस्यवा जयते हनः उषति दिव मातरः शुद्धोदकं समर्पयामि कृतन्ते शर्कराम् मधुर्वातरितायते मधुशरन्ति सिन्धवः माधवीर्नः सन्तु औषधीः मधुनकमुदोखसो मधुमत्पातिवग्मरजः मधुर्यूरस्तुनः पिता मधुमान्नो वनस्पतिर्मधुमानस्तु सूर्यः माधवेर्गावो भवन्तु नः मधु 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 पुष्परेण समद्भूतं सुस्वादो मधुरं मधु तेजः पुष्टिकरं दिव्यां स्नानार्थं प्रतिगृह्यताम् त्रिगुणात्मकाय दुर्गा देव्यै नमः मधुस्नानं समर्पय मधुस्नानान्ते शुद्धोदकम् शुद्धोदकं ॐ मातु समाज्यात् बहुतः संभृतं प्रेकादाज्यम् पशुस्तांश्चक्रे वायव्यारण्यं ग्राम्याश्चरे शुद्धोदकान्ते शर्कराम् अपघोरसमुद्वयसघुं सूर्ये सन्तघुं समाहितम् अपघोरस्य जोरसस्तम्भो गृह्णामितममुपयमगृहीतो सीन्द्र यद्वाष्टं गृह्णामि एकतेजो निरिन्द्र यद्वाष्टतमम् मा इक्षुषा समुद्भूतां सकरां पुष्टिकारिका मलापहारिका दिव्या स्नानार्थं प्रतिगृह्यतां त्रिगुणात्मकायै दुर्गा देव्यै नमः शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकम् ॐ मा त्वां गन्धर्वाघमस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान्यक्ष्मादमुचियत गन्धर्वं दुराधर्षां नित्यपुष्टां करीषिणी ईश्वरीं सर्वभूतानां तामिहोपक्वै श्रियम् मनसः काममाकूतिं वाचा सत्यमसीमयि पशूनां रूपमन्नसिया मयि श्रीः श्रयतां यशः भगवत्यै नमः शुद्धोदकं समर्पयामि बालः सर्वशुद्धबालो मणिवादस्ताश्विनः शीतः शीताक्षोरुणस्ते रुद्राय पशुपतये कर्णजमावलिप्ता रुद्रनभोरूपाः
हरिद्रांगन्यता देवी सुख सौभाग्यदायिनी तस्मात्तं पूजयाम्यत्र प्रसन्नो भव सर्वदा देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि भूर्भुवः स्वः दुर्गादेव्यै नमः स्नानयम् हरिद्रोदकं समर्पयामि तदन्ते शुद्धोदकं गंगा च यमुना चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी स्नानार्थं प्रतिगृहीयताम्। श्रृंगी ओ श्रृंगी देना डबड़ना ृंगी ृंगी अनेक शस्त्रस्ताशो अनेकास्त्रधारणे कुमारी चेक कन्या चे केशोरी योति यदि ये प्रौढ़ा चे प्रौढ़ा च वृद्ध माता बल प्रदा महोदरी मुक्त केशी घोर रूपा महाबला
सिंदूर कर पोर मधुत्रयेण विलेख्ययन्त्रं विधिना विधेयो भवे सदा धारयते पुरारी भौमावास निशामग्रे चंद्रे सद्गसांगते विलिख्य प्रपटे स्तोत्रं सभवे संपदां पदं ओम रात्रीत्या दशकरच सूक्तशकशकोणलो भारद्वाजो से रात्र देवता देवी महाद्रिपाठेगा उपमापे सत्त महाकृष्ण व्यक्तमस्तावसरणे व्यादय उपदय विवाकारं विरणेश्वरुत्तरदिव रात्रि स्तोमं निजिगिसे उमा विश्वेश्वरे जगद्धात्रे विशत संहारकारणे निद्रा भगवती विष्णुरतुलं ते स प्रभो ब्रह्मोवाच्योतं स्वाहातं सुगातं हि वसत्कारा सुरात्मका सुदातं मक्षेदिते तथा मात्रात्मकास्तार्धमात्रास्तायद्य यानुचार्य सिद्धातमेव संध्या सावित्रे तम देवी जननी प्रातोयत धारते विसंतोयत सृजते जगत् विष्णु सरेण अहम सोमं तस्कार भूषणं भगं ददामि अहम विष्णु मुरुग्रमं ब्रह्मांड पद प्रजापतिं ददामि अहम ददामि द्रविणं महस्मते सुपरापि यजमानाय सर्वदे अहम राष्ट्रे संगमनि वसुनां युगसुरकमजीयानां अहम सवे पितरमस्य मूल धनुर्मयो नपसंता समुद्रिय एवं वेद सदस्देवीं संपदमाप्नोति ते देवा अपूर्वनमो देवी महादेव्ये शिवाय सर्वतं नमः नमः प्रकृते वक्रायनीयताः प्रणतासदां तामग्निवर्णां तपसा ज्वलन्ती वैरोचनीं कर्म फलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्ये महे असुराणाश्रित्रे नमः देवीं वाच्यमजयन्ता देवास्तां विश्वरूपाः पशवोद्धि सानो मन्देशमूर्जं दुहाना धेनुर्वाकसमानुपसृष्टैतु कालरात्रिं ब्रह्मस्वां वैष्णवीस्कन्दमातरं सरस्वतीमहितं दक्षोदितनोमा पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ते च धीमहि तन्नो देवी प्रचोदयात् सेसा याज दाना असुरा रक्षांसि साचा यक्षाः सिद्धाः सेसा सत्पदस्तमांसि सेसा ब्रह्म विष्णु द्रोपणी सेसा प्रजापतिं द्रोणा सेसा गरणक्ष ज्योतींसि
कलाकाष्ठादिकाल रूपिणीतामहं प्रणोमि नित्यं पापापहारिणी देवी मुक्ति मुक्ति प्रदायिनी मनन्तां जां श्रुतां शरण्यां शिवदां शिवां वियधिकारिषं युक्तं वीतिहोत्र समन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थ साधकं एवमेकाक्षं ब्रह्मायतिहा शुद्धचेतसाध्यायन्ति परमानन्दामय ज्ञानं पुराश्रय वाङ्मय ब्रह्मसूस्तस्मात् सस्क्रं वक्र समन्वितम् ूपिणी यस्याः प्रथम नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचार्य विघातिनी नमामि भो भीतोऽहं संसारानवतारिणी इदम् अथर्वशीर्षं योधीते स पञ्चाथर्वशीर्षं फलमाप्नोति इदम् अथर्वशीर्षं ज्ञावा योजां स्थापयति सतलक्षं तत्त्वापि सोचा सिन्धिं न विन्दति यतमश्रोत्रं चास्य पुनश्चर्या भरिस्विडा दशवारं पणिदस्तु सद्याः पापैः प्रमोचति महादुर्गाणि तद्धि महादेव्याः प्रसादतः सायमधीयानो दिवस्कृतं पापमनाशयति प्रातर्ध्येन रात्रे कृतं पापमनाशयति सायं प्रातःप्रयुञ्जानो पापो भवति निशीतिरुद्रे सन्ध्यायां जप्त्वा वाक्सिद्धिर् भवति नूतनायां प्रतिमायां जप्त्वा नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राण प्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठां प्राणानां प्रतिष्ठां भवति भौमस्मिन्या महादेवी संवृतो जप्त्वा महामृत्युन्तर्दिश महामृत्युन्तर्द्य एवं वेदित्युपनिषदौ महामृदरे विश्वश्चरामि अहमादित्युर्द्विश्वदेवैः अहं मित्रा वरुणो भावभैर्विन्द्राग्नहं विश्ववा अहं सोमं माहानसं विवर्म्यहं त्वष्टार्मद्भूषणं भगम् अहं ददामि द्रविणं भस्मकेशं परावेजमानाय सर्वोदये अहम राष्ट्रीय संगमसी वो संगमनी वसूनाम चिकित्सी प्रथमा जिया नाम तामा देव्या पैदतो पुरुत्रा वरिष्ठात्रा भूया वेशयंती मयाशो अन्नमत्तियो वसतियः प्राणयतिय ईं शृणोदुक्तम् अवन्तवो मां तोपश्रयन्ति श्रुति श्रुतश्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेऽपि यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहम रुद्राय धनुरात्रो मे ब्रह्मद्विशेषदवे हन्तभावो अहम जनाय शमदं कृणोम्यहं द्यावा पृथिवी आवेश अहम सुवे पितरमस्य मूर्धन्वयो नस्वन्तः समुद्रे त्वो विदिष्टे भुवनानि वसोत्तामोद्यावर्षणोपस्पसामि अहमेवाद्यव प्रवाम्य रवाणा भुवनानि विश्वापरो दिवापर एन पृथिव्ये तावति महीनां सम्भवो ॐ नमो देवी महादेवी शिवाय स तन्नमामकृते रुद्राय अतः प्रकाशताम् रुद्राय नमो नित्याय गौरी धात्री नमो नमः ज्योत्स्नाय चंद्ररूपिणे शुकाय सदनमा कल्याणे प्रणदा प्रत्ये सिद्धे गुरु मो नमो नमः नेरिके गुरुदा नमः शर्माण्डे दी नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिणी ख्यातिरते विकृष्णाय धूमराय सदतम नमः स्वाम्याय रुद्राय तासस्य नमो नमः नमो जगत प्रतिष्ठाय देवी कृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमाय शक्ता नमस्तस्य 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 नमो नमः या देवि सर्वभूतेषु चेतनी विधीयते नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु बुद्धिरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु निद्रारूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु सुक्षुदारूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु सुक्षायारूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु शक्तिरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु तृष्णारूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु शान्तिरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु जातरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु रजारूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु शान्तिरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु सुरतारूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु कान्तिरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु कान्तिरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु लक्ष्मीरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु मृत्युरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु स्मृतिरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु दयारूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु दुष्टरूपेण सन्तता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु मातृरूपेण सन्तता नमस्तस्यै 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 नमो नमः
ज्ञादेवी सर्वभूतेषु भ्रांति रूपेण संसार नमस्ते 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाग्रस्य भूतेषु तत्त्वस्य व्याप्तदेवी नमो नमः चित्रूपेण्य कृष्णमेतद्व्यभिसदगत् नमस्तस्य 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 नमो नमः स्तुतासुरी पूर्वमभीष्ट संश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः या साम्प्रतं चोधतु दैत्यतापितै रस्माभिरीसा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भाति विनम्रमूर्तिभिः ओं मंगं हरिपुलकभूषणमाश्रयन्ते भृङ्गाङ्गदेव मुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम माङ्गलदेवताय मुकुदा मुहुर्विदधते वदने मुरारे प्रणहितानि गतानि मालादृशो मधुकरे महोपलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं रवे द्विषोऽपि ईशन्निषीदतु मयि क्षणमे क्षणार्ध मिन्द्रीवरोदरसहोदरवेन्दिराय आमीलिताक्षिमधिगं न्यमुदामुकुन्दम् आनन्दकन्दमदिमेशमनङ्गतन्त्रम् आकीकरस्थितिकनीनिकपक्ष्मनेत्रम् भुवि भवेन्मम भुजङ्गशयाङ्गनाय बहवन्तरे महर्षिता श्रितितोऽस्तु भेया हरावरीव हरिणीलमयी विहति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुलालिललितो रसिकैटभारे धाराधरे स्फुरति यादडिदङ्गुलीव मातु समस्तजगतां महणीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं परं प्रथमतः किल मधुमातिनि मन्मथेन मय्यापदे तदिदमाक्षरमेक्षणार्धम् मन्दालसञ्चमकरालयकर्ण्यकाय जयानुपवनो मसिविन्न किञ्चन विहङ्गशिशो विषण्णे दुष्कर्म धर्ममपनीयचिराय रूढम् नारायण प्रणयने नयनाम्बुवा ईशापि श्रेष्ठ मतयो प्रियया ृष्टि पदं सुलभमां ल
कृष्ण कमल दर देखते निष्ठां पुष्टिं कृषिष्ठ मम पुष्करवे स्थिराय गीते वतेति गरुड ध्वज सुन्दरेति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिते प्रलयकेलि सुसंस्थिताय कशेन्नमास्त्रिभुवने गगुरास्त श्रुतियै नमोऽस्तु शुभकर्म फल प्रसूत्यै श्रुतियै नमोऽस्तु रमणीय गुणार्णवाये सत्यै नमोऽस्तु शतपात्रनिकेतनाय पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभाये नमोस्तु नाली कनिहारणाय नमोस्तु रघुदोदधिजाम्बवृत्ते नमोस्तु सोमामृतसोदराय नमोस्तु नारायणवल्लभाय सम्पत्कराणि सकले त्रियनन्ददानि साम्राज्यदानि विभवानि सरोहाचि त्वद्वन्दनानि दुरितारणोद्यतानि मामेव मातरणि शाङ्कलयन् यत् कटाक्ष समुपासन विधिः सेवकस्य सकलार्थ सम्पदः सन्तनोति वचनाङ्गमानसे स्वामुरारिहृदयेश्वरीं भजे सरसि जनीलये सरोजभस्ते धवलतमान् शुके गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरीप्रसिद्धमयीयम् एकस्तिभि कनककोऽप्रमुखाश्रेष्ठा सर्वाहिनी विमलचारुजदाल्पलुलाङ्गी प्रतृणमामि जगतां जननीमशेषा लोकाधिनाथिगृहिणीमृताधिहोत्रे कमले कमलाक्षवल्लभे त्वं करुणापूरितरङ्गितैरपाङ्गैः अवलोकय मामके किञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतभिरमुभिरन्वहम् त्रयी मयि त्रिभुवन मातरं रमां गुणाधिरा गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः अम्बे अम्बिगेम्बालिके नमानयदिगसना सस्वगः सुवल्लिकान् कम्पीलवासिनिम् श्रीश्चतेष्मी सपदया वभो रात्रे पार्श्वे नक्षत्राणि रूपमशिविनो व्यातम् अशृणन्निकाणामम् मयि काणधृकलोकम् मयि काण पवकनः सरस्वती भजे कृपालिनी वदे जिजम्बश्रुधिया वसुः भगवती नमः महाभिषेकान्ते शुद्धोदकम् ॐ मां शुद्धवालः सर्वशुद्धवालो मणिवार्ताश्विनाः शीतः शेताक्षोरुणस्ते रुद्राय पशुपतये कर्णा जामावलितरुद्रनभोरूपाः पर्जन्याः शुद्धोदक्ष्णानम्